आंग्लशासक स्थापितस्य धरोहरीभूतस्य मुजफ्फरपुरस्थस्य धर्म समाज संस्कृत महाविद्यालयस्य व्याकरण विभागीयः सह प्राचार्यः डॉक्टर भगवन्नारायण मिश्रोऽस्मि। मया आचार्य चतुर्थ सेमिस्टरे अध्येतृभ्यः वैयाकरणेभ्यः अन्तेवासिभ्यः संस्कृत भाषा विज्ञान विषयम् आधृत्य कानिचित् लघुत्तरीयाणि प्रश्नोत्तराणि पाठयितुं प्रस्तुतीक्रियन्ते। तत्रादौ केचन श्लोकाः श्राव्यन्ते, श्लोकाः वर्तन्ते यत् अपारे काव्यसंसारे प्रणेता हि प्रजापतिः यथास्मै रोचते शास्त्रं तथेदं परिवर्तते। अन्यः श्लोकः वर्तते पदे वर्णाः न विद्यन्ते वाक्ये स्वयवान च वाक्यापदानामत्यन्तं प्रविवेको न कश्चनः। अन्योपि वर्तते यथा पदे विभज्यन्ते प्रकृति प्रत्ययादयः अपोद्धारस्तथा वाक्ये पदानाम् उपवर्ण्यते यन्त ईदृशा वर्णा ईदृगर्थाभिधायिनः व्यवहारस्याय लोकस्य प्रागित्थं समयः कृतः। अग्रे भाषा वर्तते यत् वर्णात्मकम् ऐतिहासिकं तुलनात्मकम् अध्ययनानां माध्यमेन भाषायाः प्रकृतेः विकासोत्पद्यते। संरचनायाश्चाध्ययनपूर्वकम् एतेषां समेषां विषयाणां सैद्धान्तिकं निर्धारणमयं भाषाविज्ञानम्। अर्थात् भाषाविज्ञानं भाषायाः उत्पत्तेः तथा संरचनायाः विकासस्य तस्याः ह्रासस्य च अध्ययनं क्रियते। भाषाविज्ञान नामके विषये शास्त्रे यस्मिन् भाषा शब्दानाम् उत्पादितः रूपविकासः वाक्यानां संरचना प्रभृतीनां विषयाणां विवेचनं क्रियते। अनेन प्रकारेण भाषाविज्ञानस्य माध्यमेन कस्याश्चन भाषायाः वैज्ञानिकम् अध्ययनम् अपि क्रियते। एतादृशं निश्चप्रचं वर्तते। अग्रे मया वस्तुनिष्ठ प्रश्नोत्तराणि प्रस्तूयन्ते। इमानि लघुत्तरीयाणि अपि वर्तन्ते। प्रश्नः वर्तते भाषायाः मूलतमः संघटकः कः अस्ति। अस्य प्रश्नस्य उत्तरं बोह्यते ध्वनिरिति। अग्रे प्रश्नः विद्यते आङ्गिकभाषायाः सीमा कतिविधा। अस्य प्रश्नस्य उत्तरं विद्यते त्रिविधा इति। अग्रे प्रश्नः विद्यते भाषायाः लघुत्तम सार्थकः काय अस्ति। अस्य प्रश्नस्य समुत्तरं भवति स्वनिम्। अग्रे प्रश्नः विद्यते भाषाविज्ञानं किमस्ति। अस्य प्रश्नस्य समुत्तरं भवति भाषाणाम् अध्ययनम् इति। अग्रे प्रश्नः विद्यते अपभाषायाः कियन्तो विशेषताः सन्ति। अस्य प्रश्नस्य उत्तरं बोह्यते यथा चतस्रः। अग्रे प्रश्नः विद्यते कस्मिन् वेदाङ्गे
ध्वनिविज्ञानस्य विवेचना दरीदृश्यते। अस्य प्रश्नस्य समुत्तरं वैविध्यते शिक्षावेदाङ्गे। अग्रे प्रश्नः वैविध्यते यत् कूटभाषायाः कियन्ति रूपाणि। अस्य प्रश्नस्य समुत्तरं विद्यते चत्वारि इति। अग्रे प्रश्नः विद्यते आकृति उच्चारणकालयोः मापकः यन्त्रविशेषो कः। अस्य प्रश्नस्य समुत्तरं भवति स्पेक्ट्रोग्राफः। अग्रे प्रश्नः विद्यते कृत्रिमभाषायाः अवलम्बने कियन्ति कठिनानि सन्ति। अस्य समुत्तरं भवति चत्वारि इति। अग्रे प्रश्नः क्रियते यत् भाषा कस्य साधनं विद्यते इति। अस्य प्रश्नस्य समुत्तरम् अस्ति विचारविनिमयस्य। अग्रे प्रश्नः विद्यते भाषायाः स्वाभाविक निबलता भवन्ति। अस्य प्रश्नस्य उत्तरं भवति तिस्रः इति। अग्रे प्रश्नः विद्यते भाषायाः विकास सोपानानि कियन्ति कानि च तानि इति। अस्य प्रश्नस्य समुत्तरम् अस्ति चत्वारि, क्रमशः आंगिकभाषा, वाचिकभाषा, लिखितभाषा, यांत्रिकभाषा इमे वर्तन्ते। अग्रे प्रश्नः बोभूयते यत् विभाषाणां भाषा पदग्रहणे कानि साधनानि कारणानि वा इति। अस्य प्रश्नस्य समुत्तरं भवति 9। अग्रे प्रश्नः विद्यते मध्य भारतीय आर्यभाषायाः समयः कः। अस्य प्रश्नस्य समुत्तरं विद्यते 500 ईस्वी पूर्वतः 1000 ईस्वी वर्षपर्यन्तम्। अग्रे प्रश्नः प्रस्तूयते यत् भाषोत्पत्तेः सिद्धान्ताः कति संख्यकाः सन्ति। अस्य समुत्तरं विद्यते 11। अग्रे प्रश्नः वर्तते माहेश्वरसूत्राणाम् उत्पत्ति कस्मात् जाता। अस्य प्रश्नस्य उत्तरं भवति शिवस्य डमरू निनादात्। अग्रे प्रश्नः विद्यते आधुनिक भारतीय आर्य भाषाणां कियन्तो विशेषताः सन्ति। अस्य प्रश्नस्य समुत्तरं भवति 7 इति। अग्रे प्रश्नः विद्यते भाषोत्पत्तिविषये प्लेटो महोदयस्य कः सिद्धान्तः। अस्य प्रश्नस्य उत्तरमस्ति रणनसिद्धान्तः इति। अग्रे प्रश्नः विद्यते भाषायाः धातुसिद्धान्तस्य प्रतिपादकः कः वर्तते। अस्य प्रश्नस्य समुत्तरं प्रस्तूयते मैक्स् मुल्लरः। अग्रे प्रश्नः विद्यते प्रकृतिसिद्धान्तः केनुमतः। अस्य प्रश्नस्य उत्तरं भवति जर्मन विदुषा हर्डर महोदयेन। अग्रे प्रश्नः विद्यते आधुनिक भारतीय आर्यभाषा योगात्मिका अयोगात्मिका
वा अस्य प्रश्नस्य समुत्तरं प्रस्तूयते यत् योगात्मकः। अग्रे प्रश्नः विद्यते अनुकरणसिद्धान्तः केन प्रदत्तः। अस्य प्रश्नस्य समुत्तरं प्रस्तूयते मैक्स् मूलर् महोदयेन। अग्रे प्रश्नः वर्तते पश्चिमी हिंदी कस्याः भाषायाः विकल्पिका विकसिता जाता। अस्य प्रश्नस्य उत्तरं भवति सौरसेनी भाषायाः। अग्रे प्रश्नः विद्यते संकेतसिद्धान्ते कियन्तो असङ्गतयः। अस्य प्रश्नस्य समुत्तरं प्रस्तूयते चतस्रः इति। अग्रे प्रश्नः विद्यते पश्चिमी हिंदी भाषायाः प्रमुखाः विभाषाः कियन्त्यः। अस्य प्रश्नस्य समुत्तरं भवति पञ्च इति। अग्रे प्रश्नः विद्यते आवेगसिद्धान्ते कियन्तो दोषाः। अस्य प्रश्नस्य उत्तरं भवति अष्टौ। अग्रे प्रश्नः विद्यते राजस्थानी भाषायाः अन्तर्गता विभाषाः कियन्त्यः। अस्य उत्तरं भवति चतस्रः। अग्रे प्रश्नः विद्यते अनुकरणसिद्धान्ते कियन्त्यो विप्रतिपत्तयः। अस्य समुत्तरं भवति पञ्च इति। अग्रे प्रश्नः विद्यते संस्कृतं कस्य परिवारस्य मुख्या भाषा अस्ति। अस्य प्रश्नस्य समुत्तरं भवति भारत यूरोपीय परिवारस्य संस्कृतं प्रमुखा भाषा अस्ति इत्यमेव पाठयित्वा मया विरम्यते। अग्रे पुनः पाठयिष्यामि।